अष्टमोऽध्यायो हरिः ओं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे शुच्च मे चित्तञ्च म आधितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परुगुंखि च मे शरीराणि च म आयुश्च मे जरा च मे यज्ञेन कल्पन्ताम् ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे वश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रधिमा च मे वर्हिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे विश्वं च मे महच्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सुक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ताम् रीतं च मे व्रतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे यज्ञेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे यात्रं च मे सोश्च मे प्रसोश्च मे शीरं च मे लयश्च मे यज्ञेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे वसीयश्च मे श्रेयश्च मे वसीयश्च मे यश्च मे यज्ञेन कल्पन्ताम् ऊर्क च मे सुनता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे यज्ञेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे शीतं च मे नं च मे चुच्च मे यज्ञेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविज्ञं च मे सुगं च मे सुपथ्यं च म रिद्धं च म रिद्धिश्च मे क्लप्तं च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताम् बृहयश्च मे जवाश्च मे माखाश्च मे तीलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गौधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रिपु च मे यज्ञेन कल्पन्ताम् अग्निश्च म आपश्च मे विरुदश्च म औषधयश्च मे कृष्टपश्चाश्च मे कृष्टपश्चाश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसो च मे वसतिश्च मे
कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्निंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च म उपागुंसुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धी च मे यज्ञेन कल्पन्ताम् आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वदीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे यज्ञेन कल्पन्ताम् श्रुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिकवणे च मे पूतभृच्च म आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे बव्रतश्च मे स्वगाकारश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दीतिश्च मे द्यौश्च मे अंवलयः शक्वरयो दिशश्च मे यज्ञेन कल्पन्ताम् व्रतं च म ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्विष्टिवे बृहद्रथन्तरे च मे यज्ञेन कल्पन्ताम् एका च मे त्रिशश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे यज्ञेन कल्पन्ताम् चतस्रश्च मे ष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे खट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे यज्ञेन कल्पन्ताम् त्रयविश्च मे द्वितीयवाच्च मे द्वितीयोहि च मे पञ्चाविश्च मे त्रिवश्च मे तुर्यवाच्च मे
तुर्यो हि च मे यज्ञेन कल्पन्ताम् पष्टवाक् च मे पष्टो हि च म उक्षा च मे वसा च म ऋषभश्च मे वेहश्च मे नडवाश्च मे धेनुश्च मे यज्ञेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हरपते स्वाहान्ने मुग्धाय स्वाहा मुग्धाय वेनगुंसीनाय स्वाहा वीनगुंसीन अन्त्यायनाय स्वान्त्याय भुवनाय स्वाहा भुवनस्पते स्वाहा धीपते स्वाहा प्रजापते स्वाहा यन्तेरान्मित्रायो जन्ता सृजमन ऊर्जेत्वा वृष्टेत्वा प्रजानान्त्वाधिपत्यायो आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पताग्गं श्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनो यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पताग्गं स्वरयज्ञेन कल्पतां पृष्ठं यज्ञेन कल्पतां जज्ञो यज्ञेन कल्पतां स्तोमश्च जजुश्च ऋक्षसाम बहच्च रथन्तरञ्च स्वरदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेट् स्वाहा शान्ताध्यायो हरिः ॐ मरीचं वाचं प्रपद्ये मानो जजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजसहोजो मयि प्राणापानौ यन्मे छिद्रं चक्षुषोरधयस्य मनसो वातितृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जसुपति ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्र आभुवदूति सदा व्रत सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानां मगुं हिष्टो मदसन्धसौ दृढाचिदारजेवसु अभिखुणा सखीनामभिता चरित्रणां शतं भवास्युतिभिः कया त्वन्ना उत्याभिप्रमन्दसे व्रखन् कया स्तोत्रभ्याभरौ इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे सञ्चतुक्पदे शन्नो मित्रः संवरुणः सन्ना भवत्तर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रम सन्नो वातपवताग्गं सन्नस्तो पातु सूर्यः सन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्घतु अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणारातहव्या सन्न इन्द्रा पूषणा वाजसातोषमिन्द्रा सोमा सुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथ्वीनो भवानक्षराणि वेशनि यच्छनः सर्म सुप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरंगमा बवोजस्य यायक्षन्जिन्वतो आपो जनयथा च न द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयो शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः
क्षमा शान्तिरेधि दते द्रगुं हमा मित्रश्च मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे दते द्रगुं हमा जोक्ते संद्रसि जिव्यासं जोक्ते संद्रसि जिव्यासं नमस्ते हरसे शोचिखे नमस्ते अस्त्वजिर्खे अन्यास्ते अस्मुत्पन्तु हेतयो पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तो विद्युते नमस्ते स्तनित्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप औषधय सन्तु दुर्मित्रियास्तस्मै सन्दुयोस्मान्द्वेष्टि जञ्च वयं दिक्मौ तच्चक्षुर्देव हितं पुरुस्तात् शुक्रमुच्चरतौ पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं बभ्रवाम शरदः शतमदीनाः शाम शरदः शतं भूयश्च शरदः शतात् स्वस्ति प्रार्थनाः ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोदाः पयस्वतीः प्रदिशः सन्तु मह्यं विष्णोरराटमसि विष्णोः स्नप्तेस्थो विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरातरेभ्यो सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्रुपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरो सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहिगुंसीः निवर्तयाम्यायुखेनाध्यायो प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वाइखवैदानागुं रसो यस्साम सर्वेखामेवैनमेतद्वैदानागुं रसेनाभिषिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु अनेन पूजनपूर्वक रुद्राभिषेककर्मणा कृतेन
श्रीभवानी शंकर महारुद्र प्रीयतां न मम सदाशिवार्पणमस्तु। शिव नमः पार्वती पतये हर हर महादेव हर।